श्रीविष्णुस्तव राजः पद्मोवाच योगेन सिद्धविबुधैः परिभाव्यमानम् लक्ष्म्यालयं तुलसी काचित्भक्तभृङ्गम् गङ्गारसं हरिपदाम्बुजमाश्रयेऽहम् गुम्फन्मणिप्रचयघट्टितराजहंसिञ्जस्सूनूपुरयुतं पदपद्मवृन्दम् पीताम्बराचलविलोलचलत्पताकम् स्वर्णत्रिवक्रवलयं च हरे स्मरामि जङ्गे सुपर्णगलनीलमणिप्रवृद्धे शोभास्पदारुणमणिद्युतिचञ्चुमध्ये आरक्तपादतलम्ब लोके क्षणोत्सवकरे च हरे स्मरामि ते विचित्रे चञ्चत्पतत्रिमुखनिर्गतनामगीता विस्तारितात्मयशसी च हरे स्मरामि विष्णोः कटिं विधिकृतान्तमनोजभूमिम् नानागुणप्रकृतिपीतविचित्रवस्त्रां ध्याये निबद्धवसनां कगपृष्ठसंस्ता शातोदरं भगवतस्त्रिवलिप्रकाश मावर्तनाभिविकसद्विधिजन्मपद्मं नाडीनदीगणरसोत्तसितान्त्रसिन्धुम् ्यायेण्डकोशनिलयं तनुलोमरेकम् वक्षः पयोदितनयार्कुचकुङ्कुमेन हारेण कौस्तुभमणिप्रभयाविभातम् श्रीवत्सलक्ष्महरिचन्दनजप्रसूना मालोचितं मालो भगवतः सुभगं स्मरामि बाहुसुवेशसदनौ वलयाङ्गदादी शोभास्पदौ दुरितदैत्यविनाशदक्षौ तौ दक्षिणौ भगवतश्च गदासुनाभा तेजोर्जितौ सुललितौ मनसा स्मरामि वामौ भुजौ मुररिपो श्यामौ करीन्द्रकरवन्मणिभूषणाढ्याौ रक्षाङ्गुलिप्रचय चुम्बितजानुमध्यौ पद्मालया प्रियकरौ रुचिरौ स्मरामि कण्ठं मृणालमलं मुकपङ्कजस्य रेखात्रयेण वनमालिकया किं वा विमुक्तिवशमन्त्रः कसत्पलस्य वृन्दं चिरं भगवतः सुभगं स्मरामि वस्त्राम्बुजं दशनहासविकासरम्यम् रक्तादरौष्टवरकोमलवाक्सुदाढ्यं सन्मानसोद्भव लोकाभिराममलं च हरे स्मरामि सूरात्मजावसतगन्धमिदं ब्रूपल्लवं कामोत्सवं च सञ्चिन्तयामि हरिवक्त्रविलासदक्षम् कर्णौ लसन्मकरकुण्डलगन्धलोलौ नानादिशां च नवसश्च विकासगेहम् लोलालकप्रचय चुम्बनकुञ्चिताग्रौ लग्नौ हरेर्मणिकिरीटतटे स्मरामि फालं विचित्रतिलकं प्रियचारुगन्ध गोरोचनारचनयाललनाक्षिसक्यम् ललनाक्षिसक्यम् ब्रह्मैकदाममणिकान्तकिरीटजुष्टम् ध्यायेमनोनयनहारकमीश्वरस्य श्रीवासुदेवचिकुरं कुटिलं नानासुगन्धिकुसुमैः स्वजनादरेण दीर्घं रमाहृदयगाशमनं दुनन्तं ध्यायेऽम्बुवाहरुचिरं हृदयाब्जमध्ये मेघाकारं सोमसूर्यप्रकाशम् सुब्रूनासं शक्रचापैकमानं लोकातीतं पुण्डरीकायताक्षम् विद्युच्चैलं चाश्रयेऽहं त्वपूर्वम् दीनं हीनं सेवया दैवगत्या। गत्या पापैस्तापैः पूरितं मे शरीरम् लोभाक्रान्तं शोकमोहादिविद्धम् कारुण्यात्वं पाहि मां वासुदेव ये भक्त्याद्यां ध्यायमानां मनोज्ञां व्यक्तिं विष्णोः षोडशश्लोकपुष्पैः स्तुत्वा नत्वा पूजयित्वा विधिज्ञाः शुद्धा मुक्ता ब्रह्मसौख्यं प्रयान्ति पद्मेरितमिदं पुण्यं शिवेन परिभाषितम् धन्यं यशस्य मायुष्यं स्वर्ग्यं स्वस्त्ययनं परम् पठन्ति ये महाभागास्तेमुच्यन्तेऽहं सोकिलात् धर्मार्तकाममोक्षाणां परत्रेहफलप्रदम् इति श्रीकल्किपुराणेन भागवते भविष्ये पद्मा प्रोक्तो श्री राजः